ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ರಾಷ್ಟ್ರೀಯ ಹೆಣ್ಣು ಮಕ್ಕಳ ದಿನದ ಶುಭಾಶಯಗಳು ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ವಿಡಿಯೋವನ್ನು ಶುರು ಮಾಡುವ. ಇವತ್ತು ಮಾರ್ಕಂಡೇಯ ಜಯಂತಿ. ಈ ದಿನ ನಾವು ಸ್ವತಃ ಮಾರ್ಕಂಡೇಯ ಮಹರ್ಷಿಗಳೇ ಹೇಳಿರುವ ಶಕ್ತಿಶಾಲಿ ನರಸಿಂಹದೇವರ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ 100 ವರ್ಷಗಳಲ್ಲಿ ಸಿಗುವ ಫಲ ಇವತ್ತು ಒಂದೇ ದಿನದಲ್ಲಿ ಸಿಗ್ತದೆ. ಸಂಕಟಗಳು ನಮ್ಮ ಹತ್ರ ಕೂಡ ಬರುವುದಿಲ್ಲ. ಶ್ರೇಯಸ್ಸು ಆಯಸ್ಸು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ದುಷ್ಟಶಕ್ತಿಗಳು ನಾಶವಾಗಿ ಹೋಗ್ತವೆ ಮತ್ತು ಕಾಲ ಅಂದ್ರೆ ಮೃತ್ಯು ಭಯದಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ. ಮಾರ್ಕಂಡೇಯ ಮಹರ್ಷಿಗಳು ಅಲ್ಪಾಯುಷ್ಯವನ್ನು ಹೊಂದಿದ್ರು. ಆದ್ರೆ ಅವರು ಮಹಾಮೃತ್ಯುಂಜಯ ಮಂತ್ರವನ್ನು ರಚಿಸಿ ಅದರ ಜಪ ಮಾಡಿ ಶಿವದೇವರ ಆಶೀರ್ವಾದ ಪಡ್ಕೊಂಡು ದೀರ್ಘಾಯುಷಿಗಳಾದ್ರು. ನಂತರ ಅವರು ಹಲವು ಮಂತ್ರ ಸ್ತೋತ್ರಗಳನ್ನು ರಚಿಸಿದ್ದಾರೆ. ಮಾರ್ಕಂಡೇಯ ಮಹರ್ಷಿಗಳು ಹೇಳಿರುವ ಶಕ್ತಿಶಾಲಿ ನರಸಿಂಹ ಮಂತ್ರವನ್ನು ಇವತ್ತು ನಾವು ಕೇಳುವ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಪ್ರದೋಷ ಕಾಲದಲ್ಲಿ ಯಾವ ವೃಕ್ಷದ ಕೆಳಗೆ ಲಕ್ಷ್ಮೀದೇವಿ ವಾಸಿಸುತ್ತಾರೆ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಅಶ್ವತ್ಥ ವೃಕ್ಷ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶೋಭಾರಾಣಿ. ಶೋಭಾರಾಣಿಯವರೇ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಮಾರ್ಕಂಡೇಯ ಮಹರ್ಷಿಗಳ ತಾಯಿಯ ಹೆಸರೇನು? ಎ, ದಮಯಂತಿ ದೇವಿ, ಬಿ, ರುಕ್ಮಿಣಿ ದೇವಿ, ಸಿ, ಮನಸ್ವಿನಿ ದೇವಿ, ಡಿ, ಬಕುಳಾದೇವಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮಾರ್ಕಂಡೇಯ ಜಯಂತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಮಾರ್ಕಂಡೇಯಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ, ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲ್ ಅನ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನ ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ ವಿಷ್ಣು ಚಕ್ರಂ ಮಹಾಚಕ್ರಂ ಕಾಲಚಕ್ರಂ ತು ವೈಷ್ಣವಂ. ಶ್ರೇಯಃ ಕಸ್ಯ ಭವೇದತ್ರ ಇತಿ ಚಿಂತಾಪರಾ ಭವನ್ ತದಾ ಕ್ರುದ್ಧೋ ನೃಸಿಂಹಸ್ತು ದೈತೇಂದ್ರ ಪ್ರಹಿತಾನಪಿ
विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि
विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि
विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि
विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि
विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि
विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवं श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि
विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवम् श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवम् श्रेयः कस्य भवेदत्र इति चिन्तापराभवन् तदा क्रुद्धो नृसिंहस्तु दैतेन्द्रप्रहितानपि विष्णुचक्रं महाचक्रं कालचक्रं तु वैष्णवम् ಧನ್ಯವಾದಗಳು.